ओम श्री गुरुभ्यो नमः। हरिः ओम। उपनो वाजा अध्वरमृभुक्षा देवा आयातपतिभिर्देवयानैः यथा यज्ञं मनुषो विक्ष्वा आसुदधिध्वेरण्वासुदिनेष्वह्नां देवो हृदे मनसे सन्तु यज्ञाजुष्टा आसो अद्य घृतनिर्णिजो गुः प्रवस्सुतासो हरयन्त पूर्णाः कृत्वे दक्षा आयर्षयन्त पीताः त्र्युदायं देवहितं यथा आवस्तोमो वाजारुभुक्षणो ददेवाः जुह्वे मनुष्वदुपरासु विक्षुयुष्मे स च बृहद्दिवेषु सोमं पीवो अश्वाश्रुचद्रथा हि भूता यः शिप्रावाजिनः सुनिष्काः इन्द्रस्य सूनो शवसो न पातो नु वश्चेत्यग्रियं मदाय ऋभुमृभुक्षणो रयिं वाजे वाजिन्तमञ्युजम् इन्द्रस्वन्तं हवामहे सदा सातममश्विनम् सेदृभवोऽयमवथ यूयमिन्द्रश्च मर्त्यं सधीभिरस्तु सनिता मेधसा आतासो अर्वता विनो वाजारुभुक्षणः पथश्चितनयष्टवे अस्मभ्यं सूरयस्तुता विश्वा आशा आस्तरीषणि तन्नो वाजारुभुक्षण इन्द्रना सत्या रयिं समश्वं तर्षणिभ्य आपुरुषस्तमघत्तये। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।